रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दनराम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो शिरसा गृणामि श्रीरामचन्द्रचरणो शिरसा नमामि मे रामचन्द्रोदयालोर् नान्यं जाने नैव जानेन जानं लोकाभिरामं भृणरङ्गधीरं प्राचीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुतातुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुद्धमुख्यं श्रीरामदूतं शरणं प्रपद्ये कुजन्तं राम रामेति मधुरं मधुराक्षरम् आरुल्याकविताशाखां वन्दे वाल्मीकिकोकिलं वदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भयो भयो नमाम्यहम्